हरे नमः गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 30 वामनावतारम् चक्रेण संव्यतिहतोऽपि बलिर्महात्मा शुक्रेण जीवितधनुः क्रतुवर्तिदोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोके चक्रे वशे स तव चक्रमुखातभीतः पुत्रार्तिदर्शनवशात् अतिथिर्विषण्णा पुत्रार्तिदर्शनवशात् अतिथिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वं भूजनं तनुतिथं हि भयोव्रताख्यं सा त्वादशाघम् असरद्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामाश्च दुर्भुजबभुः स्वयमाविरासीः नम्राञ्चदामिग भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलभन् अयासीः त्वं काश्यपे तपसि सन्नितधं तथानि प्राप्तोऽसि गर्भमतितेः प्रणुतोऽभिधात्रा प्रासूद च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तम् अभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले हृदधूर्यघोषे पद्माञ्जलिं जय जयेति नुतः पितृभ्यां त्वं दक्षिणे पडुतमं वडुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्ची तण्डाजिनाक्षवलयादिभिरर्च्यमानः देदीप्यमानवपुः ईशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृता स्वमेधम् कात्रेण भावि महिमोचितगौरवं व्यावृण्वदेव धरणीमसलयन्नयासीः छत्रं पुरोष्मधिरनार्धमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुं तां नर्मदोत्तरधडे हयमेधशालाम् आसेदुषि त्वयि रुचादवरुन्धनेत्रैः पास्वान् किमेष दहनोतु सनत्कुमारः योगीनुगोयमिति शुक्रमुखैः शशङ्के आनीधमाशु प्रगुभिर्महसाभिभूदैः त्वां रम्यरूपमसुरः पुलगावृताङ्गः भक्त्या समेध्य सुकृती परिणज्य पादौ भक्त्या समेत्य सुकृती परिभूज्य पादौ तत्तोऽयम् अनवधृतमूर्तनीतीर्थतीर्थं तत्तोऽयम् अन्वधृतमूर्ध्नि तीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासदोणुदधितं दिदिजो विलेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं स त्वं विभो गुरुपुरालय पालयेधाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।